च यस्यास्ति वक्षसि वृन्दावनविहारं तं श्रीकृष्णं हृदि चिन्तये। श्रीमच्छिक्षापत्री भाष्ये षण्णवत्युत्तर एकशततमः श्लोकः। आर्षभो भरतः पूर्वं जडविप्रो यथा भुवि अवर्ततात्र परमहंसैर्वृत्यं तथैव तैः। आर्षभ इति पूर्वं प्रथमजन्मनि आर्षभः श्रीऋषभदेवपुत्रः भरताख्यो राजऋषिः। आर्षभ इति विशेषणं भरताख्य राजान्तरव्यावृत्त्यर्थं। जडविप्रः जन्मान्तरे जडाख्यः विप्रसन् भुवि यथा अवर्तत तथैव परमहंसैः तैः साधुभिः अत्र लोके वृत्यं वर्तितव्यम् इति सम्बन्धः। उत्तमानात्मवैरिदूरेषु केवलः इति विश्वात् उत्तमानात्मवैरिदूरेषु केवलः इति विश्वात् पराः अक्षयत्वात् सर्वोत्तमाः। मा लक्ष्मीः यस्य सः परमः यद्वा परान् धर्मवैरिणो मिनाति नाशयतीति परमः यो स चासौ हंसः विष्णुः परमहंसः। हंसो विहङ्गभेदे स्यादकर्णे विष्णौ हयान्तरे इति विश्वः। परमहंसशब्दस्यापि विष्णुवाचकत्वं दुर्वासितात्मगतये कुयोगिनां भिदा परमहंसाय नमः परमहंसाय पूर्णाय निभृतात्मने इत्यादौ प्रसिद्धम्। स विद्यते उपास्यत्वेन येषाम् इति परमहंसाः तैः वैष्णवैः इत्यर्थः। हर्ष आदिभ्यो अच इत्यच यद्वा परमस्यात् प्रधानाद्योः ओङ्कारेऽपि तथोच्यते इति महेश्वरोक्तेः। परमः सर्वथा प्रधानभूतो हंसः विष्णुः येषाम् इति परमहंसाः। विष्णुं विना अन्यत् सर्वमपि येषां गौणं भवति तैः। हंसशब्दो विष्णुपर्यायः श्रीभागवतेऽपि बहुशो दृश्यते। हंसाय तस्मै शुचिसद्मने नमः। हंसाय दह्रनिलयाय निरीक्षकाय उपासते तपोनिष्ठा हंसं मां मुक्तकिल्बिषाः। हंसः सुपर्णो वैकुण्ठः हंसे गुरौ मयि भक्त्यानुवृत्त्या। हंसाय संयतिगिरे निगमेश्वराय तत्रापि हंसं पुरुषं महाहंसाय धीमहि इत्यादौ। परमहंस इति प्रथमान्तपाठस्तु समञ्जस एव। परमहंस इति प्रथमान्तपाठस्तु समञ्जस एव। कहाँ इति परमहंसैः ऐसा है ना। परमहंसः परमहंसो जडविप्रो यथा अवर्तत तथा तैर्वृत्यमित्यर्थः। अस्मिन् पक्षे तथा शब्दस्य सादृश्यवाचकत्वात् तेषामपि परमहंसत्वमुक्तं वेदितव्यम्। जडविप्रवर्तनं तु तत्रापि वजनसङ्गाच्च भृशमुद्विजमानो भगवतः कर्मबन्धविध्वंसनश्रवणस्मरणगुणविवरणं चरणारविन्दयुगलं मनसा विदधतु इति।
इत्यादि श्री भागवत पंचमस्कंधोक्तं वेदितव्यम्। अत्र परमहंसाद्विविधा लोकशास्त्रयोः प्रसिद्धाः सन्ति। अलिंगा अवधूतलिंगाश्चेति तत्राद्याः शुकादिवत् प्रायशो दिग्वाससः। तथा च जाबालोपनिषदि श्रूयते यथा जातरूपो रूपधरो निर्द्वन्द्वो निष्परिग्रहः तत्त्वब्रह्ममार्गे सम्यक् सम्पन्नः शुद्धमानसः प्राणसन्धारणार्थं यथोक्तकाले विमुक्तो भैक्षमाचरन् उदरपात्रेण लाभालाभौ समौ भूत्वा शून्यागारदेवगृहतृणकूटवाल्मीकवृक्षमूल कुलालशालाग्निहोत्र नदीपुलिनगिरिकुहरगन्धरकन्दरकोटरनिर्झरस्थली स्थण्डिलेष्वनिकेतवास्य प्रमत्तो निर्ममः शुक्लध्यानपरायणो अध्यात्मनिष्ठः अशुभकर्म निर्मूलनपरः संन्यासेन देहत्यागं करोति स परमहंसो नाम इति। अन्येतु श्रीभागवतादिप्रसिद्धजडभरत श्रीदामादिवत् अवधूतवेषाः अवधूतस्य जनैः अवमतस्य पुरुषस्य वेष इव वेषो येषां ते तथोक्ताः। अस्तु अग्रेपि अस्ति, एतावत्पर्यन्तं पश्यामः। तैः वर्तितव्यं वृत्त्यम् इति विधानं। तैः नाम कैः? मदीयैः साधुभिः मदाश्रितैः साधुभिः इति तत्र अन्वयः। नाम साधूनाम् आचारः एव इदानीमपि निर्वक्ति। साधुभिः एवं वृत्यं। कथं वृत्यं? परमहंसैर्वृत्यम्। अत्र परमहंसैः तैः वृत्यं वर्तितव्यं, तथैव वर्तितव्यं। कथं चेत् यथा भुवि जडविप्रः अवर्तत तथा तैः मदीयैः साधुभिः वृत्यम् इति अन्वयः। जडविप्रः विप्रः ब्राह्मणः जडविप्रः जडसदृशः विप्रः जडवत् आसीत् तादृशः विप्रः। कोऽयं पूर्वमासीत्, कोऽयं भरतः। सः भरतः आऋषभः। ऋषभस्य अयम् आर्षभः, ऋषभस्य पुत्रः इत्यर्थः। ऋषभदेवः तत्पुत्रः भरतः, स च जडविप्रः जन्मान्तरे आसीत्। जन्मान्तरे जडविप्रः सः यथा आसीत् तथा मदीयैः तैः साधुभिः वृत्यं वर्तितव्यम्। जडभरतसदृशवृत्तिः भवेदित्यर्थः। किम् उपपादयति पश्यन्तु। पूर्वं तव यदा भरतरूपेण अवततार तस्मात् पूर्वं ब्राह्मणः आसीत्, विप्ररूपेण आसीत्, जडभरतरूपेण अवततार सः भरतः। आऋषभः श्रीऋषभदेवपुत्रः।
कः भरतः कोऽयं भरतमुनिः भरतऋषिः ऋषभदेवस्य पुत्रः अतः राजऋषिः राजा आसीत् खलु आऋषभः भरतः इति किमर्थम् उक्तमिति चेत् भरताः अनेके वर्तन्ते अतः ऋषभदेवपुत्रः योऽयं भरतः स एव अत्र उद्दिष्टः सः जडविप्रः कदा आसीत् इति चेत् पूर्वमासीत् यदा भरतरूपेण अवततार तस्मात् पूर्वं जडविप्रः आसीत् जन्मान्तरे अतः तद्वदति आऋषभः इति विशेषणं भरताख्य राजान्तरव्यावृत्यर्थं भरतः इत्येवं रूपेण अन्येपि बहवः राजानः वर्तन्ते तान् सर्वान् व्यावर्त्य अयं ऋषभदेवस्य पुत्रः योऽयं भरतः वर्तते तमेव वक्ति अत्र सः ऋषभदेवपुत्रः भरतः पूर्वस्मिन् जन्मनि पूर्वं जडविप्रः आसीत् जडभरतः आसीत् विप्ररूपेण अवतारं प्राप्तवान् आसीत् विप्ररूपेण अवतारं प्राप्य तदवसरे यथा आसीत् तथा वर्तितव्यम् यदा ऋषभदेवपुत्रः भरतरूपेण आसीत् तथा न वर्तितव्यं तदानीं तु राजऋषिः तत्पूर्वतने जन्मनि ब्राह्मणवटुः ब्राह्मणकुमारः तदानीं सः जडभरतसदृशः आसीत् जडभरतः कः जडभरतः आसीत् तदानीं सः भरतस्य पूर्वं जन्म कस्य भरतस्य ऋषभदेवपुत्रस्य भरतस्य अतः जडविप्रः कदा आसीत् चेत् जन्मान्तरे जडाख्यः विप्रः सन् भुवि यथा अवर्तत भूमण्डले यथा सः अवर्तत तथैव वर्तितव्यम् कैः साधुभिः मदीयैः परमहंसैः साधूनां कृते परमहंसः इत्येवं रूपेण शब्दम् उपादाय उपवर्णयति विष्णुं तं नारायणं एकमेव परमकारणत्वेन रूपेण मत्वा ये जीवनं यापयन्ति ते परमहंसाः तत् स्पष्टयति सा तैः तथैव परमहंसैः तैः साधुभिः वर्तितव्यम् अत्र श्लोके वृत्यम् इति प्रयोगः वृत्यम् इत्यस्य वर्तितव्यम् इति व्याख्यानं वृत्तिः तेषाम् एवं भवेत् कथं भवेत् जडभरतसदृशवृत्तिः भवेत् सः यथा अवर्तत तथा येभिः साधुभिः वर्तितव्यम् परस्यादुत्तमानात्मवैरिदूरेषु केवलः परस्यादुत्तमः परशब्दः उत्तमरूपे अर्थे वर्तते आत्मवैरी सोपि परः वो तो अलग है वो तो पर है ये तो हमारा है वो तो पर है तदानीं आत्मापेक्षया भिन्नः एषः अस्माकीनः मत्पक्षीयः सः परपक्षीयः शत्रुः तदर्थेपि अस्ति परशब्दः पश्यतु परस्यात् उत्तमान् आत्मवैरी वैरी दूरेषु परः नाम दूरे वर्तते दूररूपार्थेपि वर्तते परः
नाम केवलः इत्यपि अर्थः इति विश्वात् विश्वकोशः परः अक्षयत्वात् सर्वोत्तमः परः उत्तमः क्षय एव नास्ति एतस्य कृते अतः सः सर्वोत्तमः परस्यात् उत्तमे अर्थे सर्वोत्तमः परमः परः समीचीनं मः इत्यस्ति खलु परमः इति मा नाम लक्ष्मीः परः नाम उत्तमः सर्वोत्तमः सर्वोत्तमः मा लक्ष्मीः यस्य सः परमः सः परमः चेत् सर्वोत्तमलक्ष्मीविशिष्टः सः नारायणः एव परमः यद्वा परान् मिनोति इति परः परशब्द परमः मी इत्यस्ति मिनोति इति मिः मः मिनोति नाम नाशयति इत्यर्थः नै मिनोति सत्यं मिनोति नाम नाशः मिनोति मिनोति इत्यस्य नाशयति इत्यर्थः तदाधारेण द्वितीयम् अर्थं वक्ति परान् मिनोति इति परमः तत्र मा लक्ष्मीः परः उत्तमः उत्तमः लक्ष्मीः यस्य समीपे श्रीमान् सः परमः परान् मिनोति इति परमः परान् शत्रून् परपक्षीयान् विनोति नाशयति इति परमः परमः च असौ हंसः परमहंसः स चासौ हंसः परमहंसः किं नाम हंसः हंसो नाम विष्णुः स चासौ हंसः विष्णुः परमहंसः हंसो हंसः विष्णुः इत्यस्य कथम् अर्थो भवति हंसो विहङ्गभेदे स्यादर्के विष्णौ हयान्तरे इति विश्वः विश्वकोशः हंसः विहङ्गभेदे स्यात् अर्के विष्णौ हयान्तरे इति पुनः विश्वकोशः हंसशब्दः विहङ्गभेदे अस्ति विहङ्गभेदः इति चेत् पक्षिभेदः तत्रापि अस्ति एवम् अर्केऽपि हंसः इति प्रयोगः सूर्यः एवं विष्णौ अपि हंसशब्दः हयान्तरः हयः नाम अश्वः ते एतादृशः एकः अश्वः सः अपि हंसशब्देन उच्यते इति हंसशब्दः बहुवर्थेषु वर्तते अत्र हंसशब्दः विष्णुवर्थे वर्तते परश्चासौ परमश्चासौ हंसश्च परमहंसः समझ में आया परमहंस शब्दस्यापि विष्णुवाचकत्वम् दुरवासितात्मगुणे गुणगतये कुयोगिनां विदा परमहंसाय नमः परमहंसाय पूर्णाय विभुस्वरूपाय
विभूता निभृतात्मने इत्यादौ प्रसिद्धम् दूरवशिता देखिए स विद्यते विष्णुवाचकत्वेन रूपेण परमहंस शब्दः अस्ति परमश्च असौ हंसः परमहंसः अतिश्रेष्ठः हंसः इत्यर्थः श्रेष्ठः सः एव विष्णुः नारायणः एव सः परमः अपि तत्र दुरवसितात्मगतये कुयोगिनां भिदा परमहंसाय तत्रापि परमहंसशब्दप्रयोगः अस्ति सः विष्णुवाचकत्वेन रूपेण वर्तते एवं नमः परमहंसाय पूर्णाय निभृतात्मने पूर्णरूपेण विद्यमानः यः सर्वं बिभर्ति निःशेषेण भरणं करोति एवं रूपेण विद्यमानः यः सः परमहंसः सर्वस्य निःशेषेण भरणं तु विष्णुः नारायणः एव करोति अतः अत्र नारायणशब्दः भगवद्वाचकः एव परमहंसशब्दः भगवद्वाचकः और एक वाक्य नमः परमहंसाय पूर्णाय निभृतात्मने निभृतात्मने पूर्णाय परमहंसाय नमः नाम विष्णवे नमः विष्णुरेव पूर्णः स एव निभृतात्मा इत्यादौ प्रसिद्धम् स विद्यते उपास्यत्वेन येषाम् इति परमहंसाः सः हंसः विष्णुः उपास्यत्वेन यस्य अस्ति सः परमहंसः हंसः विष्णुः सः उपास्यत्वेन प्रधानः येषां ते परमहंसः हंसः प्रधानः परमः श्रेष्ठः उत्तमः येषां कथम् उत्तमः उपास्यत्वेन रूपेण उत्तमः अन्येषां सर्वेषाम् उपासनानाम् अपेक्षया हंसोपासनं वरम् विष्णोः नारायणस्य उपासनं परं श्रेष्ठम् इत्येवं रूपेण मन्वानः सः विद्यते उपास्यत्वेन येषामिति परमहंसः तैः वैष्णवैः अर्ष आदिभ्यो अच हर्षादि गणपठितः गणपाठः भवति खलु तत्र गणपाठे हर्षादिगणः इति एकः गणः तद्गणे पठितः भागः यो अस्ति सः हर्षादिगणपठितः विद्वा परमहंसाः ते तत्र अच् प्रत्ययः आयाति अनेन परमहंसः इति भवति यद्वा परमः स्यात् प्रधानाद्योः ओङ्कारेऽपि तथैव तथोच्यते परमः नाम प्रधानः एवं ओङ्कारेऽपि प्रधानशः परमशब्दः प्रयुज्यते नाम प्रणवः परमः प्रधानः परमः प्रणवः अपि इति विश्वकोशः इति महेश्वरोक्तेः परमसर्वथा परमः सर्वथा प्रधानभूतः परमः नाम सर्वथा प्रधानभूतः हंसः कः विष्णुः परमः परमः प्रधानभूतः विष्णुः नारायणः येषां ते परमहंसाः विष्णुं विना अन्यत् सर्वमपि येषां गौणं भवति सत्यं खलु विष्णुः नारायणः एव श्रेष्ठः तर्हि तदितरत् सर्वं तेषां कृते मुख्यं नास्ति अन्यत् सर्वं गौणं
नाम अन्यत् सर्वं तदाधारितम् अन्यत् किमपि अस्ति चेदपि विष्णु अन्तर्यामिकं नारायण अन्तर्यामिकमेव भवति स्वतन्त्ररूपेण कस्यापि सत्ता नास्ति भगवद् अन्तर्यामित्वेन रूपेण एव हंसशब्दो विष्णुपर्यायः श्रीभागवतेऽपि उक्तः बहुशः दृश्यते बहुप्रकारेषु बहुस्तरेषु विष्णुपर्यायत्वेन रूपेण हंसाय तस्मै शुचिसद्मने नमः हंसाय तस्मै हंसाय शुचिसद्मने हंसाय सद्दो सद्मा नाम गृहं वेश्म सद्मनिकेतनं शुचि नाम पवित्रं पवित्रसद्मात्मने पवित्रगृहात्मने तस्य विष्णोः नारायणस्य संस्पर्शेन सः भूमिविशेषः एव पूर्णरूपेण पवित्रो भवति शुचि सद्मने पवित्र सद्मा पवित्र गृहात्मने हृदय गुहायां पवित्र रूपेण विद्यमाने स्थाने सः भवति पवित्र गृहात्मने इत्यर्थः तादृशाय हंसाय नमः विष्णवे नमः श्रीभागवते एव बहुशो दृश्यते इत्युक्तं खलु तत्र एकं तु शुचिसद्मने नमः इत्युक्तं द्वितीयं वक्ति हंसाय दह्रनिलयाय निरीक्षकाय हंसाय दह्रनिलयाय परमहंसः हंसः सः निलयः एवञ्च सः निरीक्षकः कस्य समेषां सर्वेषां कथं निरीक्षणं करोति अस्माकम् अन्तः स्थित्वा दहरं विपाप्मा इति वदति खलु दह्रनिलयः इति चेत् दहरनिलयः दहरः कः अन्तराकाशः अन्तराकाशमेव निलयरूपेण भवति यस्य सः अन्तर्निलयः पश्यतु हंसशब्दः अत्र विष्णुपर्यायत्वेन रूपेण प्रोक्तः यः अन्तर्यामिरूपेण भवति दहरोऽस्मिन् अन्तराकाशः तस्मिन् यदन्तः तदुपासितव्यं तस्य अन्तः विद्यमानः अयम् इति उपासते तपोनिष्ठा हंसं मां मुक्तकिल्बिषाः स्वयं वक्ति मां मुक्तकिल्बिषाः मुक्त्यर्थं यद मुक्तकिल्बिषाः मुक्तपाप्मान किल्बिषाः नाम पापं मुक्तकिल्बिषाः नाम मुक्तपाप्मानः ये परं पापं पूर्णरूपेण परित्यजन्ति ते इत्यर्थः हंसाय मुक्तकिल्बिषाय तपोनिष्ठा हंसं मां मुक्तिकिल्बिषाः तपोनिष्ठा हंसं मां हंसः सुपर्णो वैकुण्ठः तत्रापि हंसशब्दः हंसः सुपर्णः वैकुण्ठः इति समानरूपेण उपपादयति हंसः विष्णुः सुपर्णः गरुडः वैकुण्ठः धाम हंसे गुरौ मयि भक्त्यानुवृत्त्या मयि भक्त्या अनुवृत्त्या मयि भक्तिरपि भवेत्
हंसाय संयति गिरे निगमेश्वराय हंसाय संयति गिरे निगमः नाम वेदः वेदेश्वराय वेदेषु सर्वत्रापि ईश्वररूपेण उत्कीर्णमानाय हंसाय विष्णवे नमः इति विष्णुमेव उक्ति तत्रापि हंसं पुरुषं भागवतवचनं महाहंसाय हंसाय विद्महे महाहंसाय धीमहि तन्नो हंसः प्रचोदयात् तत्रापि हंसाय विष्णवे इत्यर्थः महाहंसाय इति महाहंसशब्देनापि तस्य उत्कीर्तनं करोति परन्तु तत्रापि महाहंसाय धीमहि इति प्रयोगः अस्ति विष्णुं धीमहि इत्यर्थः एवं बहुत्र हंसशब्दः विष्णुपर्यायत्वेन रूपेण प्रयुक्तः यस्य परमहंसः अस्तु अग्रिमे वाक्ये